ॐ नमः शिवाय श्रीशिवमहापुराणम् उमासंहितायाम् अथ पञ्चविंशोऽध्यायः कालज्ञानम् व्यास उवाच सनत्कुमारसर्वज्ञत्वत्सकाशान्मया मुने स्त्रीस्वभावा श्रुता प्रीत्या कालज्ञानं वदस्व मे सनत्कुमार उवाच इदमेव पुरा पार्वती परमेश्वरं श्रुत्वा नानाकथां दिव्यां प्रसन्नां सुप्रणम्यतं पार्वत्युवाच भगवस्व ज्ञात मे सकल मत यर्चन तो मंत्र अद्याशयस्वे कालचक्रम प्रति प्रभो मृत्युचि यथा देव किं प्रमाण तथा मे नाथ यद्य तव तव वल्लभास्तया दिव्या प्रत्युवाच महेशर ईश्वर उवाच सत्य ते कथ्या ये शास्त्रोत्तम येन यास्त्रेण देवेशी नरिकाला प्रबु्यते अह पक्ष तथा मसम ऋतु चायन वत्सरो स्थूल सूक्ष्मिहैर्बिंतर्गतस्तहम संप्रवक्ष्या शृणुत सुंदरी लोकानाथ वैराग्या मुधुना अकस्मात् पाण्डुरं देह मूर्ध्वरागं समन्ततः तदा मृत्युं बीजानीयात् प्रिये मुखं करण तथा चक्षुर्जुहास्तम्भो यदा भवेत् तदा मृत्युं बीजानीयात् षड्मासाभ्यन्तरे प्रिये रौरवानुगतं भद्रे ध्वनिना कर्णये धृतम् षड्मासाभ्यन्तरे मृत्युर्ज्ञातव्या कालवेदिभिरविशोमाग्निसंयोगात् यदोद्योतं न पश्यति कृष्णं सर्वे समस्तं च षड्मासं जीवितं तथा वामहस्तो यदा देवी सप्तां स्पन्दते प्रिये जीवितं तु तदा तस्य मासमेकं न संशयः उन्मीलयन्ति गात्राणि तालुकं सुष्यते यदा जीवितं तु तदा तस्य मासमेकं न संशयः नासातो स्रवते यस्य त्रिदोषे पक्षजीवितं वक्त्रं कण्ठं च शुष्येत षड्मासान्ते गतायुसा। स्थूलजुह्वा भवेद् यस्य द्विजा क्लिद्यन्ति मामिनि षड्मासाज्जायत मृत्युश्चिह्नैस्तैरुपलक्षयेत् अम्बुतैलघृतस्थं तु दर्पणे वरवर्णिनि न पश्यति यदात्मानं विकृतं पलमेव च षड्मासायु सविज्ञेयः कालचक्रं विजानता अन्यच्च शृणुदेवेशे येन मृत्युर्विशुध्यते शिरोहीनां यदा छायां स्वकीयामुपलक्षयेत् अथवा छायया हीनो मासमेकं न जीवति आङ्गिकानि मयोक्तानि मृत्युचिह्नानि पार्वती वायस्थानि ब्रुवे भद्रे चिह्नानि शृणुसाम्प्रतम् रश्मिहीनं यदा देवी भवि सोमार्कमण्डलं द्रश्यते पाटलाकारं मास मासार् तेन विपद्यते अरुन्धती महायानम् इदं लक्षणवर्जितम् अदृष्टतारको योऽसौ मासमेकं स जीवति दृष्टे ग्रहे च दित्योहः षड्मासाज्जायते ध्रुवम् उतथ्यं न ध्रुवं पश्येद्यदिवारभिमण्डलं रात्रौ धनुर्यदा पश्येन्मध्याह्ने चोल्कपातनम् वेष्टते गृद्रकाश्च षड्माुर्न संशय ऋषया स्वर्गपन्थ दृश्य नाबरी षडमासाबीजनीयात कालबेदी अकस्माद्राहुनाग्रस्त सूर्य वह सोममेव दिक्चक्र भ्रातवत्त पशेत मियेते स्फुट नीला भिर मक्षिका भिश्च अकस्माद् विष्ट्यते दुमान मासमे कमितस्य आयुर्ज्ञातव्यं परमार्थतः मूर्dnिका काकपोटस्य शिरस चाक्रम्यतिष्ठति शीघ्रं तो म्रियते जंतुर्मासैकेन संशयः एवम चारिष्ट भेदस्तु वायस्तासमुदारिता मानुषाणां मितार्थाय संक्षेपेण वदाम्यहं हस्तयोरुभयोर्देवी यथा कालं विजानते, वामदक्षिणयोर्मध्ये प्रत्यक्षं चेत्युदाहृतम् एवं पक्षौ स्थितौ द्वौतो समासा सुरसुन्दरी सुचिरभूत्वा स्मरन् देवं सुस्नाता संयतेन्द्रियः

संपुटक कारहस्तो तो पूर्वधिं मुखसंस्थिता स्मरिन नवात्मक मंत्रम् यावत् अष्टो तरम् सतम् निरिक्षयेततो हस्तो प्रतिपरवणियत्नता तस्मिन् परवणिसारेखा दृश्यते ब्रंग्शनिभा तत्तथो हिमर्ते रगे या कृष्णे सुक्ले तथा प्रिये अधुना नादजं वक्षे सङ्क्षेपात्काललक्षणं गमागमं विदित्वा तु कर्म कुर्यात्क्षृणुप्रिये आत्मविज्ञान आत्मविज्ञानं शुश्रोणी आत्म वारं कृज्ञात्वा तु यत्नतः क्षणं त्रुटिर्लवं चैव निमेषं काष्ठकालिकं मुहूर्तकं तुहोरात्रं पक्षमासर्तुवत्सरम् अब्दम युगं तथा कल्पं महाकल्पं तथैव च एवं साहरते काला परिपाट्या सदाशिवः वामदक्षिणमध्येतोपथित्रयमिदं स्मृतं दिनानि पञ्चचारभ्य पञ्चविंशद्दिनावधि वामाचारगतौ नादाप्रमाणं कथितं तव भूतरन्ध्रं दिशश्चैव ध्वजश्च वरवर्णिनि वामचारगतो नादा प्रमाणं कालवेदिनः ऋतोर्विकारभूताश्च गुणास्तत्रैव भामिनि प्रमाणं दक्षिणं प्रोक्तं ज्ञातव्यं प्राणवेदिभिः भूतसख्या यदा प्राणान् वहन्ति च इडादयः वर्षस्याभ्यन्तरे तस्य जीवितं हि न संशयः दशघस्रप्रभा प्रवाहेण यब्दमानं स जीवति यब्दमेकं गतायुसं गतायुषं विशद्दिनप्रवाहेण षड्मासं लक्षयेत्तदा पञ्चत्रिंशद्दिनमितं वहते वामनाधिका जीवितं तु तदा तस्य त्रिमासं हि गतायुषः षड्विंशतिदिनमानेन मासद्वयमुदाहृतं सप्तविंशदिनमितं वहते त्वत्त्यविश्रमा मासमेकं समाख्यातं जीवितं वामगोचरे एतत्प्रमाणं विज्ञेयं वामवायुप्रमाणतः सभ्यतरे दिनान्येव चत्वारश्चानुपूर्वशः चतुस्थाने स्थिता देवी षोडश प्रकीर्तिता तेषां प्रमाणं वक्ष्यामि साम्प्रतं हि यथार्थतः षड्दिनान्यादिता था। कृत्वा सख्यायाश्चा यथा विधिः एतद एतदन्तर्गतं चैव वा वामरन्ध्रे प्रकाशितम् षड्दिनानि यथा रूढं द्विवर्षं स च जीवति मासानष्टौ बिजानीयाद्दिना न्यष्ट च तानि तु प्राणा प्राणासप्तदशे चैव बिद्धवर्षं न संशयः सप्तमासान् बिजानीयाद्दिनैषड्भिर्न संशयः अष्टघस्रप्रमेण द्विवर्षं हि स जीवति चतुर्मासा हि विज्ञेयाश्चतुर्विंशद्दिनावधि यदा नवदिनं प्राणा वा त्रिमासकं मासद्वयं च द्वे मासे विना द्वादशकीर्तिता पूर्ववत्कथिता ये तु कालं तेषां तु पूर्वकम् अवान्तरदिना ये तु तेन मासेन कथ्यते एकादशप्रवाहेण वर्षमेकं स जीवति नव तथा प्रोक्ता दिनान्यष्टमितान्यपि द्वादशेन प्रवाहेण वर्षमेकं स जीवति मासान् सप्तबीजानीया षड् घस्राश्चाप्युदाहरेत् नाडी यदा च वहति त्रयोदशदिनावधि संवत्सरं भवेत्तस्य चतुर्मासा प्रकीर्तिता चतुर्विंशद्दिनं शेषं जीवितं च न संशयः प्राणवाहा यदा वामे चतुर्दशदिनानि तु संवत्सरं भवेत् तस्य मासा षट् च प्रकीर्तिता चतुर्विंशद्दिनान्येव जीवितं च न संशयः पञ्चदश पञ्चदशप्रवाहेण नवमासान् स जीवति चतुर्विंशद्दिनान्येव कथितकालवेदिभिः षोडशाप्रवाहेण दशमासां स जीवति चतुर्विंशद्दिनाधिक्यं कथितं कालवेदिभिः सप्तदशप्रवाहेण नवमासैर्गतायुषम् अष्टादशदिनान्यत्र कथितं साधकेश्वरी वामचारं यदा देवी अष्टादशदिनावधि जीवितं चाष्टमासं तु घस्रा द्वादशकीर्तिता चतुर्विंशद्दिनान्यत्र निश्चयेनावधारय प्राणबाहो यदा देवी त्रयोविंशद्दिनावधि चत्वारा कथिता मासा षड्दिनानि तथोत्तथोत्तरे चतुर्विंशप्रवाहेण त्रिण्मासाश्च स जीवति दिनान्यत्र दशाष्टौ च संहरत्येव चारतः अव अवान्तरदिने यस्तु सङ्क्षेपात्ते प्रकीर्तिता वामचारासमाख्यातो दक्षिणं शृणु संप्रीतिं साम्प्रतम् अष्टाविंशप्रवाहेण तिथिमानेन जीवति प्रवाहेण दशाहेन तत्संस्थेन विपद्यते त्रिंशत् दस्रप्रवाहेण पञ्चायेन विपद्यते एकत्रिंशत् यदा देवी वहति च निरन्तरं दिनत्रयं तदा तस्य जीवितं हि न संशयः द्वात्रिंशत्प्राणसङ्ख्या च यदा हि वहति रविः तदा तु जीवितं तस्य द्विदिनं हि न संशयः दक्षिणा कथिता प्राणो मध्यस्थं कथयामि ते एकभागगतो वायुप्रवाहो मुखमण्डले धावमानप्रवाहेण दिनमेकं स जीवति चक्रमेतत्परा सोरि पुराविद्भिरुदाहृतम् एतत् ते कथितं देवि कालचक्रं गतायुषः लोकानां चहितार्थाय किमन्यच्छ्रोतुमिच्छति इति श्री शिव महापुराणे पंचम्यां उमा संगीतायां काल ज्ञान वर्णनं नाम पंचविंशोऽध्यायः अथ षड्विंशोऽध्यायः काल वंचनम् देव्यो वाच कथितं तो तया तो देव कालज्ञानं यथार्थतः कालस्य वचनं ब्रूहि यथा तत्त्वेन वियोगिना कालस्तो सन्निकृष्टो हि वर्तते सर्वजन्तुषु यथा चास्य न मृत्युश्च वञ्चते कालमागतं तथा कथय मे देव प्रीति कृत्वा ममोपरि योगिनां च हिताय त्वं ब्रूहि सर्वसुखप्रद शंकर उवाच श्रणुदेवी प्रवक्ष्यामि पृष्टोऽहं यत्त्वया शिव समासे नच सर्वे सामानुषानाम हितार्थता पृथ्विया पस्तथा तेजो वायुराका समिबचा एतेसामिसमायोगा सरीरम पांचबाहुतिकम आकाशस्तुततो व्यापी सर्वे संसर्वगास्थिता आकाशेतु विलीयन्ते संभवंति पुनस्तता व्यूयक वियोगे तु तदा कस्य स्वधामा प्रतिपेदिरे तस्य न अस्थिरता चस्ते सनिपातस्य सुंदरी तथा तत्र तपो मत्र बलादपि ते सर्वे सुविजानन्ति सर्वमे तन्न संशयः दिव्यवाच खमतेनयन्नस्यति घोर रूपा काला कराल काला कराल दग्धस्त्वया त्वं पुनरेव तुष्टास्तोत्रैस्तुतासां प्रकृतिस्सलिभिः त्वया स चोक्ता कथया जनानाम् अदृष्टरूपा प्रचरिष्य संशान्ति दृष्टत्वया तत्र महाप्रभावा प्रभुर्वरा ते पुनरुत्थितश्च भोकाल इहास्ति निहनते ये नदस्वत योगीवया प्रभुरात्मंत्रा परा ततनुर्महश शकर उवाच न ह्यते दिवरस्तु दैत्य संयक्षरक्षोरगमानुषैश्च ये योगिनो ध्यानपरा स देहा भवन्ति ते घ्नन्ति सुखेन कालं सनत्कुमार उवाच एतच्छ्रुत्वा त्रिभुवनगुरो प्राहगौरीभिहस्य सत्यं त्वं मे हन्यते येन कालः शंभुस्ता मकने योगिनो ये क्षिपति मनघास सकलमन घास्तक्षणुस्वैकचिता शंकर उवाच पंचभूतात्मको देहासदा युक्तस्तु तद्गुण उत्पाद्यते वरारोह तद्लीनो हि पार्थिव आकाशाजाते वायुर्वायोस्तेजा तेजसोंभो विर्द तस्मा पृथिवी भवी पृथिव्यादी भूताने ग्छति क्रमश परम धरा पंच गुणा प्रोक्ता झ्याप्चर्गुण गुना। त्रिगुण तथा तेजो वागुण इव शब्द गुणमाकाशम पृथिव्यादि कीर्ति शब्दस्पर्श्चप रसो विजहाति गुण स्व स्व तदात विपद्यते यदा गुणं विगृह्णाति प्रादुर्भूतं तदुच्यते एवं जानीहि देवेशी पञ्चभूतानि तत्त्वतः तस्माद्धियोगिनां नित्यं स्व स्वकाले सजागुणा चिन्तनीया प्रयत्नेन देवि कालजिगीषुणा देव्युवाच कथं जे जीयते कालो योगिर्भि योगिभिर्योगवित्प्रभो ध्यानेन चातमन्त्रेण तत्सर्वं कथयस्व मे शङ्करुवाच शृणुदेवी प्रवक्षा योगिना हित काम्य पर ज्ञान प्रकथनम न देय यस्य कस्यचि श्रद्धानाय दातव्य भक्तियुक्ताय धीमते अनास्तिकाय शुद्धाय धर्म निय भामिनी सुश्वासन सुसह्यायां योगम युंजीत योगवीत दीपं विनांद तो प्रजा सुक्ते सुधारयेत तर्जन्यापितौ कर्णौ पीडयित्वा मुहूर्तकं तस्मात् संश्रूयते शब्दन्वह्नि समुद्भवः सन्ध्यातो भुक्तमेवं हि चावसन्नं क्षणादपि सर्वरोगान्निहन्त्यासो जरुपद्रवकान् बहून् यश्चोपलक्ष्ये नित्यरुग् यश्चोपलक्ष्ये नित्येरा कारं घटिका द्वयं जित्वा मृत्युं तथा कामं सुक्षया पय्यटो पय्यटेदिह सर्वज्ञा सर्वदर्शी च सर्वसिद्धिमवाप्नुयात् यथा नदतिखेब्दो हि प्रावृ प्रावृडद्भिः संयतः तं श्रुत्वा मुच्यते योगी सद्या संसारबन्धनात् तथा च योगिभिर्नित्वं सूक्ष्मात् सूक्ष्मतरो भवेत् एष ते कथितो देवि शब्दब्रह्मभिधिक्रमः फलालमिव धान्यार्थी त्यजेद्बन्धमशेषतः शब्दब्रह्म तुदं प्राप्या यं केचिदन्नकाङ्क्षिणः घ्नन्ति ते मुष्टिनाकाशं कामयन्ति क्षुधां तृषां ज्ञात्वा परमिदं ब्रह्म सुखदं मुक्तिकारणम् आबाह्यमक्षरं चैव सर्वोपाधिविवर्जितम् मोहिता शब्द मृत्युपाशवशाता न नजानती पापी नस्ते कुबुद्धय तवदी संसारे विदिते विदते परे तत्व मुच्यते जन्म बंधनाद्राल महाँ जि शु प्रयत्नता सुखासने स्थित नि शब्रह्माभ्यसन्नीति शतवृद्धापुमा लाव आय सी <coughs> मृत्युजप्युत आोग्यम वीरवर्धन प्रत्यो दृश्यते वृद्धे पुनस्तरुणे जने न चोकारो न मंत्रोपी बीजं न चाक्षर अनाहतमनुच्चार्यं शब्दब्रह्मशिवं परं ध्यायन्ते देवी सततं सुधियो यत्नता प्रिये तस्माच्छब्दानवप्रोक्ता प्राणवद् प्राणविद्भिस्तुलक्षिता तान् प्रवक्ष्यामि यत्नेन नादसिद्धिमनुक्रमात् घोष गोश, घोषं कांस्यं तथा श्रृंगं घण्टां वीणां दिवन् दुंदुभिशंख शब्द तो नवम मेघ गर्जित नवभम मेघ गर्जित नव शब्द परतज्य तुंकार तो सभ्यसेत ध्यान सदा योगी पुंड पापैर्न लिप्य न शृणोति यदा शृण्वन योगाभ्यास न देवी के मियते सनस्तु योगी ठेदिवा निशं तस्मात् उत्पद्यते शब्दों मृत्युजित सप्तभिर्धिनैः सवै नवविधो देवि तं ब्रभीमि यथार्थतः प्रथमं नन्दते गोचरमात्मशुद्धिकरं परं सर्वव्याधिहरं नादं भस्याकर्षणमुत्तमं द्वितीयं नन्दते काञ्चनस्तम्भयेत् प्राणिना गतिं विषम्भूतग्रहान् सर्वान् वधनीयान्नात्र संशयः तृतीयं नन्दते शृङ् ङ्गम अविचारी नियोजयित शस्त्रोर्मारणे च प्रयोजये घण्टानादं चतुर्थं तु तो वन्दते परमेश्वरा आकर्षा सर्वदेवानाम किं पुनर्मानुसा भुवि यक्ष गंधर्व कन्याश्च तस्या कृष्टाददन्ति यथेप्सितां महासिद्धिं वीणा तु पञ्चमो नादा श्रूयते योगिभिः सदा तस्मादुत्पद्यते देवी दूरादर्शनमे बहिः ध्यायतो वंशनादं तो सर्वतत्त्वं प्रजायते दुन्दुभिं ध्यायमानस्तु जरा विवर्जिता, शङ्खशब्देन देवे सिकामरूपं प्रपद्यते योगिनो मेघनादेन न विपत्सङ्गमो भवेत् यश्चैकमनसा नित्यं तुङ्कारं ब्रह्मरूपिणं किमसाध्यं न तस्यास्ति यथामतिवरा नने सर्वदर्शी च कामरूपी व्रजत्यसौ न विकारैः प्रयुज्येत शिव एव न संशयः एतत्ते परमेशाने शब्दब्रह्मस्वरूपकं न वदा सर्वमाख्यातं किं भूय श्रोतुमिच्छसि इति श्रीशिवमहापुराणे पञ्चम्याम् उमासंहितायां काल वचन वर्णनम नाम षड्विशोध्याय अथ सप्तोध्याय काल वचन वचनशिवप्रातिवर्णन दिव्युवाच वास्तु तन्मे योगाकाशसमुद्भव ते सचक्ष यदि प्रभु शंकर उवाच पुरामे सर्वमाख्यातं योगिनां हितकाम्यया कालं जिज्ञा कालं जिगावया हरत, सम्यक् वायोर्लिङ्गं यथा भवेत् तेन ज्ञात्वा दिनं योगी प्राणायाम प्राणायामपरास्थितः स जयत्यागतं कालं मा सार्धे नैव सुन्दरी हृतस् हृत्स्थो वायुसदा वह्निर्दीपकासोऽनुपावकः सवायाभ्यन्तरो व्यापी वायु सर्वगतो महान् ज्ञान विज्ञान मुत्सवर्वय प्रवर्तने निर्जि तो वायुस्तेना सदा तिष्ठे जरा योगरता सम्य धारणाध्यान तत् लोहकारो यथा वस्त्र मापूर्य मुख तो मुने साधे वायुना कर्म तोगी समभ्यसत देवा सहस्रको नेत्र पाद स्तहस्रक पृथिवी सर्वा सौग्रेष्ठांगुम गायत्री शिषा जपेद् व्याहृतिपूर्विका यायत प्राण प्राणायाम स उच्यते गतागता निवर्तं चंद्र सूर्यादयोग गृहा अद्यात सत माब्दम तपस्तत्वाकुसाग्रापा पिविद्यजा तदाप्नोति फलम देवी प्राणा धार लयकाय यो दुजा कलयमुत्थाय प्राणा याम एकमाचरित सर्वम पापम निहन्त्या सुब्रह्मलोकं सगच्छति यो तन्द्रिता सदैकांति प्राडायाम परो भवेत जरामृत्युं विनिर्जित्य वायुगाखे चरितीसह सिद्धब्य भजते रूपम कांते मेधाम पराक्रमम सौर्यम बायुसमोगत्वा सुखम स्लाग्यम वरम सुकम एतत् कथितमा मसे सम बायो योगी यत्ते जसो पिलवते तत्ते वक्षामिदे बेशी स्थित्वा सुखासनेश्वेश्वेते जनवचना हीनेतु ससिर पीुतयाते जा प्रकाशयन् मध्ये देशे वन्यकृतं भृ मध्ये प्रकाशते यस्त तन्दृतो योगी दीपैरहीनद्वान्ते पश्येन निवनमसंस्यम लूके नेत्रिक कर शाखा भी किञ्चित संपीड्द्य योगी तारं पश्यन् ध्यायेन्मुहूर्तमर्धं तमेकभावोऽपि ततस्तुतमसि ध्यायन् पश्यति ज्योतिरैश्वरं श्वेतं रक्तं तथा पीतं कृष्णमिन्द्रधनुष्प्रभं भ्रुवोर्मध्ये ललाटस्तं बालार्कसमतेजसं तं विदित्वा तु कामाङ्गे क्रीडति कामरूपधृक् कारण प्रसमावेशं कारणप्रसमावेशं परकायप्रवेशनम् अडिमादिगुणावाप्तिर्मनसा चावलोकनं दूरश्रवणविज्ञानमदृश्यं बहुरूपदृक् सन्तताभ्यासयोगेन खेचरत्वं प्रजायते श्रुताध्ययनसम्पन्ना नानाशास्त्रविशारदा ज्ञानिनोऽपि विमुह्यन्ते पूर्वकर्मवशानुगा पश्यन्तोऽपि न पश्यन्ति शृण्वानावधिरा यथा यथान्धा मानुसा लोके मूढापापविमोहिता भेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसा परस्तात् तमेव विदित्वा तिमृत्युमेति नान्याय पन्ता विद्यते प्रायणाय एषते कथिता सम्यक् तेजसो विधिरुत्तमः कालं जित्वा यथा योगी चामरत्वं प्रपद्यते पुना परतरं वक्ष्ये यथा सावधानतया <mí> न्यों देवी शृणस्वैकाग्रमानसा तुरीया भूतानां योगिनां ध्यायिना ध्यानिनां तथा सुखासने यथास्थानं योगी नियतमानसा समुन्नतशरीरोऽपि सबद्ध्वाकरसम्पुटं चञ्च्वाकारेण वक्त्रेण पिबन् वायुं शनैः शनैः प्रस्रवन्ति क्षणादा परतालुस्था जीवदा परतालुस्थः जीवदाविकाः ताजिघ्रीद्वायुनादायामृतं तक्षीतलं जलं पिबन्ननुदिनं योगी न मृत्युवसगो भवेत् दिव्यकायो महातेजा पिपासाक्षुविवर्जितः बलेन नागस्तु रघोजवेन दृष्ट्यासुपर्णा सुश्रितिस्तु दूरात् आकुञ्चिता आकुञ्चिताकुण्डलीकृष्णकेशी गन्धर्वविद्याधरतुल्यवरुणा जीवन्नरु वर्षशतं सुराणां सुमे वाक्पतिनाथ समत्वम् एवं चरन् खे चरतां प्रयाति यथेष्टचारी सुखिता सदैव पुनरन्यत्प्रवक्ष्यामि विधाना यत्सुरैरपि गोपितं तु प्रयत्नेन तत्क्षणस्वभरानने समाकुञ्चाभ्यसेद्योगीरशनां तालुकं प्रति किञ्चित्कालान्तरेणैव क्रमात् प्राप्नोति लम्बिकाम् तथा प्रस्रवते सा तु संस्कृता शीतलां सुधां पिबन्नेव सदा योगी सोमरत्वं हि गच्छति रेफाग्रं लम्बकाग्रं करतलघटनम् सुप्रपद्मस्य बिन्दोस्तेनाकृष्टा सुधेयं पतति परपदे देवतानन्दकारी सारं संसारतारं कृतकलुपतरं कालतारं सतारं येनेदं प्लाविताङ्गं स भवति न मृता क्षुत्पिपासाभिहीना एभिर्युक्ता चतुर्भिक्षितिधरतनये योगिभिर्वै धैर्यान्नित्यं कुतोन्ता सकलमपि जगद् यत् मुखप्राणपाप्रापणाय स्वप्ने देहे विधत्ते सकलमपि सदा मानयन्यच्च दुःखं स्वर्गे हिवं धरिद्रा प्रभवति च ततो वास किञ्चिच्चतुरुणां तस्मान्मन्त्रैस्तपोभिर्भृतनियमयुतैः रौपधैर्योगयुक्ता धात्रीरक्तामनुष्यैर्नयवीनययुतैर्धर्मविद्भिक्रमेण भूतानामादिदेवो दे न नहि भवति चलः संयुतो वै चतुरूणां तस्मादेवं प्रवक्षे विधिमनुगदितं छायिकं यच्छिवाख्यम् इति श्रीशिवमहापुराणे पञ्चम्याम् उमासंहितायां कालवञ्चनशिवप्राप्तिवर्णनं सप्तविंशोऽध्यायः ॐ नमः शिवाय